पूजा विश्ववेदाः कृष्णं दासं रोमाय महामस्ति दक्षिणेन विद्वाहित्वा रविगौर्मिस्त्रिवे सन्तवीमाघं प्रेमात्रमवाभिः सहित्वा परमं परम वरुणाय फलश्रेदार्क गणपति भगवान की तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादना फलश्रेदार्क मूल गणपति महाराज की मूल गणपति महाराज की श्वेतार्क मूल गणपति महाराज की श्वेतार्क मूल गोविंद श्वेतार्क मूल गोविंद श्वेतार्क मूल गोविंद महामंगल पूज्याम विजय जबरदे विजय नाम ग्रस्तोत्तमात्मा पूजां करेंगे नैवेद्यं मां संग्रहर चतुर्थी व्रతం చేసేవారు శ్రద్ధగా స్వామిని మనసులో ఇందాక దర్శనం చేసుకున్నటువంటి రూపాన్ని మనసులో స్మరణ చేసుకొని ఏ సంకల్పరీత్యా నుంచి మీరు వ్రతం ఆరంభించారో ఆ సంకల్ప కార్యసిద్ధి కలగాలని స్వామి ఏవం జగానందం బ్రహ్మములయ ప్రణవస్వరూపం అకార ఉకార మకార ఇతి తస్మాత్ తరిరావన్మాత్రం బ్రహ్మణ్యో దేవకీ పుత్రో ప్రణోం రూపమకార పరబ్రహ్మోన్ బోధీతే సాదరధీయ నోర్వాత్రిగురుంబావం నాశయతి సాయవాదకో మమాదకాత్రముచ్యతే सर्ववेद पारायण पुण्यं लभते नारायण नायुज्यमवाप्तिश्चुस्पन्दिशतु सहना भवतः गं गणपतये वक्रतुण्ड गणपतये सर्वभूतभयङ्कर सर्वदुष्टभयङ्कर सर्वदोषान्मन्त्रय मन्त्रय सर्वभयाधीनिगन्धय निगन्धय सर्वविदाविदा ओम राम ह्रीं ओम जय ओम गा ओम फट स्वाहा भगवान के जय गणेशा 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 पुरोहितः पूर्वयो देवेभ्यो दातः नमो हृदयुक्ताम्भये तदं ब्राह्मणचर्यन्तः देवाग्रेतप्रवक्षत्वानि रोमम् अश्वनव्याक्तम् सर्वं मरिदाना
तस्मैरमनामहे काशीविद्यस्करः तस्तिरमानुषेभ्यः अवफलस्तात् मोत्तरात्तात् एतत्कामनस्वरूपम् पूर्वरूपम् अकारो मध्यमरूपम् हेमत्वदण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् विश्रामोचकत्परम् दत्तं सम्पूर्णं योगी योगिनाम्बरः नमो प्राणपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय एतदर्थर्वदीर्घं योदीने सब्रह्मभूयाय कल्पतिं प्रोमः प्रयुञ्जानो अपापोन् भवति सर्वत्राधीयानो अपविघ्नो भवति धर्मार्थगान् मोक्षं च विन्दते इदमर्थर्वदीर्घविश्यायानति विद्यावान् भवति यो मोदकसहस्रेण यति समाञ्चितधर्मकाप्ति धर्मकाप्तिं सिंहास्यागतं विद्यात् नैवेद्यराज्ञेति यो दूर्वान् प्रैदीयजति तवैष्टवरामो भवति यो राजेर्यजति स हिषो त्यजति स हिषोवान् भवति